श्रीसङ्कटनाशनं स्तोत्रं श्रीगणेशाय नमः। नारदुवाच ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षकं गजवक्चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशतु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नर न च विघ्नभयं तस्य सर्वसिद्धकरं प्रभो। विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्राणं मोक्षार्थे लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासो फलं लभेत् सर्वस्तरेण सिद्धिं च लभते नात्र संशय। अष्टाभ्यो ब्राह्मणेभ्यश्व लिखित्वा यत् समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे सङ्कटनाशनं स्तोत्रं सम्पूर्णम्। ॐ गणगणपते नमो नमः। ॐ गणगणपते नमो नमः। गणगणपते नमो नमः। सिद्धिविनायक नमो नमः। गणपति बाप्पा मोरया। नमः पार्वती पते हर हर महादेव हर।